सर्वलेट मेथड्स इति प्रशिक्षणार्थं भवद्भ्यः स्वागतम्। अस्मिन् प्रशिक्षणे वयम् जेएसपी उपयुज्य सरलं लॉगिन फॉर्म निर्माणं, डूगेट मेथड उपयुज्य मानदंडानां प्रापणं, डूपोस्ट मेथड उपयुज्य मानदंडानां प्रापणं, डूगेट डूपोस्ट इत्यनयोः भेदं च ज्ञास्यामः। अत्र अस्माभिः उबंटु वर्जन 12.04, NetBeans IDE 7.3, JDK 1.7, Firefox Web Browser 21.0 च उपयुज्यमानानि सन्ति। भवन्तः भवदभीष्टं किमपि वेब ब्राउजर उपयोक्तुम् अर्हन्ति। एतस्य प्रशिक्षणस्य अनुसरणाय अवश्यं एतेषां परिचयः भवद्भ्यः भवेत्। NetBeans IDE उपयुज्य Core Java इत्यस्य, HTML इत्यस्य, Java Servlets, JSP इत्यनयोः च, नो चेत् संबद्ध ट्यूटोरियल प्राप्ते कृपया अस्माकं वेबसाइट संपर्कं कुर्वन्तु। लाइब्रेरी मैनेजमेंट सिस्टम नामकं अस्माकं वेब एप्लीकेशन निर्माण पूर्वकं वयं आरभामहे। आदौ वयं होम पेज निर्मास्यामः। होम पेज लॉगिन फॉर्म इत्यनेन युक्तम् अस्ति। एतत् अधिकृत उपयोक्तृभ्यः लाइब्रेरी मैनेजमेंट सिस्टम इत्यत्र लॉगिन करणाय अनुमन्यते। अधुना NetBeans IDE प्रति गच्छामः। अधुना वयं index.jsp प्रति गच्छामः, यच्च इतः पूर्वमेव अस्माभिः मॉडिफाई कृतम् अस्ति। होम पेज इत्यस्य निर्माणाय मया एतत् पृष्ठं परिवर्तितम् अस्ति। वयम् अस्य होम पेज इति टाइटल स्थापयामः। बॉडी इत्यस्य अन्तः बॉर्डर इक्वल टू 1 युतम् एकम् टेबल अस्ति। अत्र भवन्तः कोड दृष्टुं शक्नुवन्ति। टेबल इत्यस्मिन् अस्माभिः वेलकम टू लाइब्रेरी मैनेजमेंट सिस्टम नामकं शीर्षकं योजितम् अस्ति। पश्चात् अस्माकं समीपे किञ्चन पैराग्राफ टैब अस्ति, यच्च दिस इज द होम पेज फॉर लाइब्रेरी मैनेजमेंट सिस्टम इत्येतत् अंतर्गतम् अस्ति। अनन्तरं किञ्चन हाइपरलिंक वर्तते, यत् विजिटर होम पेज .jsp नामकं पृष्ठं प्रति लिंक करोति। एतत् पृष्ठं वयं पश्चात् निर्मास्यामः। पश्चात् अस्माकं समीपे एकं सरलं लॉगिन फॉर्म वर्तते। एतत् फॉर्म पंजीकृतवते उपयोक्त्रे लॉगिन करणाय अनुमतिं ददाति। फॉर्म इत्यस्य निर्माणात् प्राक् भवद्भिः ग्रीटिंग सर्वलेट नामकं किञ्चन सर्वलेट निर्मातव्यम्। तस्मात् अत्र प्रशिक्षणं स्थगयतु। पूर्वतने प्रशिक्षणे यथा विवृतं तद्वत् किञ्चन नूतनं सर्वलेट निर्मातु। लक्ष्यतां यत् सर्वलेट नाम ग्रीटिंग सर्वलेट इति अस्ति, अपि च यूआरएल पैटर्न ग्रीटिंग सर्वलेट पाथ इति भवेत्। एतत् फॉर्म मध्ये यूजर नेम, पासवर्ड इति च इनपुट एलिमेंट द्वयं वर्तते। अत्र एकं सबमिट बटन अपि वर्तते, यत् साइन इन इति वदति। पश्चात् एकं पैराग्राफ टैग अस्ति, यत् add user.jsp इत्यस्मै लिंक करोति। यैः एतावता अपि पंजीकरणं न कृतं तादृशेभ्यः एतत् रजिस्ट्रेशन पेज अस्ति। अधुना वयं अस्माकं greetingservlet.java प्रति गच्छामः। लक्ष्यतां यत् org.spokentutorial इत्यस्मिन् पैकेज मध्ये एव greetingservlet.java निर्मितम् अस्ति इति। अधुना एतत् सर्वलेट रिक्वेस्ट ऑब्जेक्ट तः फॉर्म डाटा फॉर्म इत्येतस्य उपयोगाय सक्षमम् अस्ति। एतत् सर्वलेट नियंत्रकः इव कार्यं निर्वहति। यत् अस्माभिः पूर्वमेव नियंत्रकः दृष्टः आसीत् इति भवद्भ्यः स्मरणम् अस्ति। अधुना नियंत्रकं सर्वलेट किं करोति इति वयं पश्यामः। फॉर्म डेटा रिक्वेस्ट ऑब्जेक्ट इत्यत्र तिष्ठति। फॉर्म डाटा मानदंडानां पुनः प्राप्तिः आद्यं कार्यम्। रिक्वेस्ट ऑब्जेक्ट इत्यत्र गेट पैरामीटर मेथड उपयुज्य एतत् कृतम्। अतः NetBeans IDE प्रति गच्छामः। डूगेट मेथड इत्यस्मिन् टङ्कयतु प्रिंट राइटर स्पेस आउट इक्वल टू रिस्पांस डॉट गेट राइटर। पश्चात् वयं फॉर्म डाटा मानदंडानां पुनः प्राप्स्यामः। अतः अग्रिम पंक्तौ टङ्कयतु स्ट्रिंग स्पेस यूजरनेम इक्वल टू रिक्वेस्ट डॉट ब्रैकेट्स अंतः डबल कोट्स च गेट पैरामीटर ब्रैकेट्स अंतः डबल कोट्स च यूजरनेम सेमीकोलन च। एतत् यूजरनेम अस्माभिः फॉर्म टैग इत्यत्र यूजरनेम निमित्तं योजितं नाम एव इति लक्ष्यताम्। एवं प्रकारेण एव वयं पासवर्ड अपि प्राप्नुमः। अतः अग्रिम पंक्तौ टङ्कयतु स्ट्रिंग स्पेस पासवर्ड इक्वल टू रिक्वेस्ट डॉट गेट पैरामीटर ब्रैकेट्स अंतः डबल कोट्स च पासवर्ड सेमीकोलन।
पश्चात् वयम् आउटपुट इत्यत्र यूजरनेम मुद्रापयिष्यामः। अतः अग्रिमपंक्तौ टङ्कयतु out dot println brackets अन्तः double quotes च hello form get method plus username। अधुना एतत् प्रोजेक्ट रन करणाय my first project इत्यत्र right click करोतु। clean and build इत्यत्र क्लिक करोतु। पुनः my first project इत्यत्र right click कृत्वा run इत्यत्र क्लिक करोतु। एवं सर्वर सक्रियं रन जायमानं च अस्ति। अनेन my first project नियोजितं अस्ति। ब्राउज़र इत्यत्र प्रदर्शितं अस्माकं होम पेज अस्माभिः प्राप्तं अस्ति। परिशील्यतां यत् पृष्ठस्य शीर्षकं होम पेज इति अस्ति इति। अत्र वयं किञ्चन सरलं लॉगिन फॉर्म द्रष्टुं शक्नुमः। अहं यूजरनेम पासवर्ड च लिखामि। अहं यूजरनेम इत्यत्र आर्या इति टङ्कयामि। अपि च पासवर्ड इत्यत्र आर्या स्टार 123 इति टङ्कयामि। पश्चात् साइन इन इत्यत्र क्लिक करोतु। हेलो फ्रॉम गेट मेथड आर्या इत्येतत् आउटपुट अस्माभिः प्राप्तम् इति वयं द्रष्टुं शक्नुमः। अधुना उपयोक्ता यूजर अत्र लॉगिन कर्तुं अशक्नोत्, यतः अस्माभिः कोड मध्ये किमपि वैलिडेशन न योजितम् आसीत्। एतत् वयं अग्रिम प्रशिक्षणे करिष्यामः। अधुना अत्र URL पश्याम। एतत् localhost colon 8080/myfirstproject/greetingservletpath प्रश्नार्थक चिह्नम यूजरनेम इक्वल टू आर्या एंड पासवर्ड इक्वल टू आर्या स्टार 123। अधुना प्रश्नार्थक चिह्नेन पेज विवरणात् फॉर्म डाटा पृथक्कृतम् अस्ति, यत् यूजरनेम पासवर्ड च अस्माभिः फॉर्म मध्ये एंटर कृतम् आसीत् तत् वयं URL अन्तः अपि दृष्टुं शक्नुमः। अधुना पोस्ट मेथड उपयुज्य तदेव कर्तुं यतामहे। अतः पुनः IDE प्रति आगच्छाम। DoGet मेथड इत्यत्र अस्माभिः यत् कोड लिखितम् आसीत् तत् कोड कॉपी कृत्वा डू पोस्ट मेथड इत्यत्र पेस्ट करोतु। अधुना हेलो फ्रॉम पोस्ट मेथड इत्यस्मात् प्रिंट एलएन स्टेटमेंट परिवर्तयामः। अधुना index.jsp उद्घाटयाम। अत्र अस्माभिः फॉर्म टैग इत्यस्य मेथड एट्रिब्यूट इत्येतत् पोस्ट रूपेण परिवर्तनीयम्। अधुना भवन्तः एतत् कोड द्रष्टुं शक्नुवन्ति। अस्माकं समीपे फॉर्म एक्शन इक्वल टू ग्रीटिंग सर्वलेट पाथ मेथड इक्वल टू पोस्ट अस्ति। अधुना वयं पुनः एतत् प्रोजेक्ट रन कुर्मः। अतः माय फर्स्ट प्रोजेक्ट इत्यत्र राइट क्लिक करोतु, रन इत्यत्र क्लिक करोतु च। अस्माभिः तादृशं आउटपुट प्राप्तं यथा अस्माभिः गेट मेथड इत्यस्य प्रयोग समये प्राप्तं आसीत्। अतः पुनः यूजरनेम पासवर्ड च टङ्कयाम। पश्चात् साइन इन इत्यत्र क्लिक करवाम। लक्ष्यतां यत् हेलो फ्रॉम पोस्ट मेथड आर्या इत्येतत् अस्माभिः प्राप्तं अस्ति इति। अधुना URL पश्याम। एतत् localhost colon 8080/myfirstproject/greetingservletpath अस्ति। अत्र वयं रिक्वेस्ट इत्यत्र URL इत्यस्मिन् फॉर्म डाटा न पश्यामः। एतदेव DoGet DoPost मेथड्स इत्येतयोः मध्ये विद्यमानः महान् भेदः। अधुना वयं जानीमः यत् गेट मेथड उपयोगः कदा, पोस्ट मेथड उपयोगः च कदा इति। गेट मेथड उपयोगः तदा भविष्यति यदा फॉर्म लघु भवति तदर्थं डाटा न्यूनं भवति। यूजर इच्छति यत् डेटा इत्यस्य विषयवस्तु URL इत्यत्र दृश्येत इति। पोस्ट मेथड उपयोगः तदा भविष्यति यदा फॉर्म बृहत् भवति तदर्थं डेटा अधिकं भवति। यूजर न इच्छति यत् डेटा इत्यस्य विषयवस्तु URL इत्यत्र दृश्येत इति। उदाहरणं पासवर्ड्स। संक्षेप रूपेण अस्मिन् प्रशिक्षणे वयं JSP उपयुज्य सरलं लॉगिन फॉर्म निर्माणं, DoGet मेथड उपयुज्य मानदंडानां प्रापणं, DoPost मेथड उपयुज्य मानदंडानां प्रापणं, DoGet DoPost इत्यनयोः भेदं च ज्ञातवन्तः। अग्रे सरणात् पूर्वं एतत् प्रशिक्षणं भवद्भिः समापितं वा इति निश्चयं कुर्वन्तु। लिंक मध्ये लभ्यमानं वीडियो पश्यन्तु। अयं स्पोकन ट्यूटोरियल प्रकल्पस्य सारांशः अस्ति। यदि भवतां सविधे उत्तमं बैंडविड्थ नास्ति तर्हि भवन्तः अवरोप्य दृष्टुम् अर्हन्ति। स्पोकन ट्यूटोरियल प्रकल्पगणः एतत् उपयुज्य कार्यशालाः चालयति, ऑनलाइन परीक्षासु उत्तीर्णेभ्यः प्रमाणपत्राणि ददाति। अधिकविवरणार्थं कृपया contact@spoken-tutorial.org प्रति लिखन्तु। स्पोकन ट्यूटोरियल प्रकल्पः टॉक टू ए टीचर परियोजनायाः कश्चन भागः अस्ति।
एतत् भारत सर्वकारस्य MHRD अधीने विद्यमानस्य राष्ट्रिय साक्षरता मिशन इत्यस्य ICT माध्यम द्वारा समर्थितम् अस्ति। अस्याः संस्थायाः विषये अधिकं विवरणम् अत्र उपलभ्यते। spoken-tutorial.org/nmeict-intro लाइब्रेरी मैनेजमेंट सिस्टम इत्येतत् कॉर्पोरेट सोशल रिस्पांसिबिलिटी प्रोग्राम द्वारा प्रमुख सॉफ्टवेयर MNC इत्यस्य योगदानम् अस्ति। एतत् स्पोकन ट्यूटोरियल निमित्तं तैः विषयस्य समर्थनमपि कृतमस्ति। अस्याः प्रतेः अनुवादिका बेंगलुरुतः नागरत्ना हेगडे, प्रवाचकस्तु विद्वान् नवीन भट्टः उपेनपत्तनम्। धन्यवादाः।